श्री ऋणविमोचनमहागणपतिस्तोत्रम् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलम् षडाक्षरम् कृपासिन्धुम् नमामि ऋणमुक्तये एकाक्षरं हेकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयञ्च नमामि ऋणमुक्तये महागणपतिम् देवं महासत्वं महाबलं। महाविघ्नहरम् शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनम् कृष्णसर्पो उपवीताञ्च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनम् रक्तपुष्पप्रियं देवं देवम् नमामि ऋणमुक्तये पीताम्बरम् पीतवर्णम् पीतगन्धानुलेपनम् पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरम् द्रुम वर्णम् द्रूम गन्धानुलेपनम् होम धूमप्रियं देवम् नमामि ऋणमुक्तये फालनेत्रम् फाल चन्द्रम् पासाङ्कुशधरं विभुम् लाङ्कृतम् देवं नमामि ऋणमुक्तये इदम् त्रणहरम् स्तोत्रम् सन्ध्यायां यः पटेन्नरः साभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति श्री ऋण विमोचन महागणपतिस्तोत्रम् ॐ श्री ऋण विमोचन महागणपतिस्तोत्रम् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडाक्षरम् कृपासिन्धुं नमामि ऋणुमुक्तये एकाक्षरं नमा एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयञ्च नमामि ऋणुमुक्तये महागणपतिं देवं महासत्त्वं महाबलम् महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीताञ्च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनम् रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीत पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरम् द्रूम वर्णम् होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रम् फाल चन्द्रम् पासाङ्कुशधरम् विभुम् लाङ्कृतम् देवं नमामि ऋणमुक्तये इदम् त्रणहरम् स्तोत्रम् सन्ध्यायां यः पटेन्नरः साभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति श्री ऋण विमोचन महागणपति स्तोत्रम् ॐ श्री ऋण महागणपति स्तोत्रम् ओ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं महाबलम् कृपासिन्धुं नमामि ऋणुमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयञ्च नमामि ऋणुमुक्तये महागणपतिम् देवं महासत्त्वं महाबलम् महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीताञ्च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनम् रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरम् ध्रूम वर्णम् होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रम् फाल चन्द्रम् पासाङ्कुशधरम् चामर लाङ्कृतम् देवं नमामि ऋणमुक्तये इदं त्रणहरम् स्तोत्रं सन्ध्यायाम् यः पटेन्नरः साभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति श्री ऋण विमोचन महागणपतिस्तोत्रम् ॐ श्री ऋणविमोचन विमोचन महागणपतिस्तोत्रम् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं। षडाक्षरम् कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयञ्च नमामि ऋणमुक्तये महागणपतिं देवं महासत्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीताञ्च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनम् रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनम् पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं द्रुमवर्णम् ध्रुम ोम धूम प्रियम् नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रम् पासाङ्कुशधरम् विभुम् च देवं नमामि ऋणमुक्तये इदम् त्रणहरम् स्तोत्रम् सन्ध्यायाम् यः पटेन्नरः षण्मोषाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति श्री विमोचन महागणपतिस्तोत्रम् ॐ श्री ऋणविमोचन विमोचन महागणपतिस्तोत्रम् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडाक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयञ्च नमामि ऋणुमुक्तये महागणपतिम् देवं महासत्त्वम् महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनम् रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनम् पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरम् ध्रूम वर्णम् होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रम् फालचन्द्रम् पाशाङ्कुशधरम् विभुम् च रलाङ्कृतम् देवं नमामि ऋणमुक्तये इदम् तृणहरम् स्तोत्रं सन्ध्यायाम् यः पटेन्नरः षण्मोषाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति श्री विमोचन ॐ श्री ऋणविमोचन महागणपति स्तोत्रम् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडाक्षरम् कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं नमा एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयञ्च नमामि ऋणुमुक्तये महागणपतिम् देवं महासत्त्वम् महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णगन्धानुलेपनम् च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनम् रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरम् पीतवर्णम् पीतगन्धानुलेपनम् पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं द्रुमवर्णम् द्रुम ोम धूम प्रियम् नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रम् पासाङ्कुसुधरम् विभुम् चमरलाङ्कृतम् देवं नमामि ऋणमुक्तये इदम् त्रणहरम् स्तोत्रम् सन्ध्यायाम् यः पटेन्नरः षण्मोषाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति श्री ऋण विमोचन स्तोत्रम् ॐ श्री ऋणविमोचन विमोचन महागणपतिस्तोत्रम् ॐ स्मरामि देव वक्रतुण्डं महाबलं महाबलम् कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयञ्च नमामि ऋणमुक्तये महागणपतिम् देवं महासत्त्वम् महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णगन्धानुलेपनम् च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनम् रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरम् ध्रूम वर्णम् होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रम् फाल चन्द्रम् पासाङ्कुशधरम् विभुम् च मरलाङ्कृतम् देवं नमामि ऋणमुक्तये इदं त्रणहरम् स्तोत्रम् सन्ध्यायाम् यः पटेन्नरः साभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति श्री ऋण विमोचन महागणपतिस्तोत्रम् ॐ श्री ऋणविमोचन विमोचन महागणपतिस्तोत्रम् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडाक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयञ्च नमामि ऋणुमुक्तये महागणपतिम् देवं महासत्त्वम् महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरम् कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णगन्धानुलेपनम् च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनम् रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरम् पीतवर्णम् पीतगन्धानुलेपनम् पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं द्रुमवर्णम् ध्रुम ोम धूम प्रियम् नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रम् पासाङ्कुसधरम् विभुम् चमरलाङ्कृतम् देवं नमामि ऋणमुक्तये इदम् तृणहरम् स्तोत्रम् सन्ध्यायाम् यः पटेन्नरः षण्मोषाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति श्री ऋणविमोचन विमोचन महागणपतिस्तोत्रम् ॐ श्री ऋणविमोचन विमोचन महागणपतिस्तोत्रम् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं महाबलम् कृपासिन्धुं नमामि ऋणुमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयञ्च नमामि ऋणमुक्तये महागणपतिम् देवं महासत्वम् महाबलं महाविघ्नहरम् शम्भो नमामि ऋणुमुक्तये कृष्णाम्बरं कृष्ण कृष्णवर्णम् कृष्णगन्धानुलेपनम् कृष्णसर्पोपवीताञ्च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनम् रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरम् पीतवर्णम् पीतगन्धानुलेपनम् पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं ध्रुमवर्णम् ध्रुम होमधूम प्रियम् देवम् नमामि ऋणुमुक्तये फालनेत्रम् फालचन्द्रम् पासाङ्कुशधरम् विभुम् च मरलाङ्कृतम् देवं नमामि ऋणुमुक्तये नमा इदं तृणहरम् स्तोत्रं सन्ध्यायाम् यः पटेन्नरः षण्मोषाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति श्री ऋणविमोचन विमोचन महागणपतिस्तोत्रम् ॐ श्री ऋणविमोचन विमोचन महागणपतिस्तोत्रम् ॐ स्मरामि देव देवेशं महाबलं महाबलम् षडाक्षरम् कृपासिन्धुम् नमामि ऋणमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयञ्च नमामि ऋणमुक्तये महागणपतिम् देवं महासत्त्वं महाबलं महाविघ्नहरम् शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्ण वर्णम् कृष्णगन्धानुलेपनम् कृष्णसर्पोपवीताञ्च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनम् रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं <sólo> देवं नमामि ऋणमुक्तये धूम्राम्बरम् ध्रूम वर्णम् द्रुम होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रम् फाल चन्द्रम् पाशाङ्कुशधरम् विभुम् लाङ्कृतम् देवं नमामि ऋणमुक्तये इदम् स्तोत्रं स्तोत्रम् सन्ध्यायाम् यः पटेन्नरः षण्मोषाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति श्री ऋण विमोचन महागणपतिस्तोत्रम् श्री ऋणविमोचन विमोचन महागणपतिस्तोत्रम् ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडाक्षरम् कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं नमा एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयञ्च नमामि ऋणुमुक्तये महागणपतिम् देवं महासत्वम् महाबलं महाविघ्नहरम् शम्भो नमामि ऋणमुक्तये कृष्णाम्बरम् कृष्णवर्णम् कृष्णगन्धानुलेपनम् कृष्णसर्पोपवीताञ्च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनम् रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं द्रुम वर्णम् ोम धूम देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रम् पासाङ्कुशधरम् विभुम् चमरलाङ्कृतम् देवं नमामि ऋणमुक्तये इदम् तृणहरम् स्तोत्रम् सन्ध्यायाम् यः पटेन्नरः षण्मोषाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति श्री विमोचन महागणपतिस्तोत्रम्